भगवते वासुदेवाय। अध पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चूर्ध्वं प्रसृतास्तस्य शाखा गुणप्रविद्धा विषयप्रबला। अधश्च मूलान्यनसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्ये हताथोपलभते नान्तो न चादिर्न न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण धीरेण छित्ता। ततः पदं तत्परिमार्गितव्यं यस्मिन् गता नो निवर्तन्ति भूयः। तामेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसिता पुराणी। निर्माणमोहादितसङ्गदोषा अध्यान्तनित्या विनिवृत्तकामा। द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गे गच्छन्तमूढा पदमद्वयं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवो लोके जीवभूतः सनातनः। मनः षष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चतुष्क्रामतीश्वर गृहीत्वैतानि संयाति। वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधिष्ठाय मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जनं वा गुणान्वितं। विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा। यतन्तो योगिनश्चैनं पश्यत्यात्मन्यवस्थितं। यतन्तोपहकृतात्मानो नैनं पश्यन्त चेतसा। यदादित्यगतं तेजो जगद्भासयतेऽखिलं। यच्चन्द्रमसि यच्चाग्नो तथेषु विद्धि मामकं। गमाविश्य च भूतानि धारयाम्यहमोजसा। पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं। दावीमो पुरुषो लोके क्षरश्चाक्षर एव च। क्षरः
तस्मिन् लोके वेदे च प्रतितः पुरुषोत्तमं यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्या बुद्धिमान् स्यात् कृतकृतश्च भारत हरे कृष्ण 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 हरे